हर हर महादेव। आज हम पढ़ेंगे रुद्राष्टाध्यायी का प्रथम अध्याय मंत्र नंबर 1 से 6 तक। श्री गणेशाय नमः। हरिः ओम। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप्त्याशः बृहत्युष्णीः ककुप्सुचिभिः शम्यन्तु त्वा द्विपदाज्याश्च तुक्पदास्त्रिपदाज्याश्च खट्पदाः विछन्दाज्याश्च सछन्दाः सूचिभिः शम्यन्तु तवा सहस्तोमाः सह छन्दस आवृतः सह प्रमा ऋखयः सप्तदैव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्वालेभिरे रथ्यो नरस्मिन् जजाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति धूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिक्रीडो जज्ञे क्रीडवन्तु विदथे क्षुधिराः यत्पूर्वं यच्छमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु।